श्रीनीलकण्ठ अघोरास्त्रस्तोत्रं विनियोगः। अस्य श्रीभगवान् नीलकण्ठ स्तोत्रस्य श्रीब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीनीलकण्ठ सदाशिवो देवता ब्रह्मबीजं पार्वती शक्तिः शिवकीलकं भगवान् नीलकण्ठ प्रीत्यर्थे जपे विनियोगः। ध्यानम् बालार्कयुततेजसं धृतजटा जूटेन्दुखण्डोज्ज्वलं नागेन्द्रैकृतभूषणं जपवटीं दत्ते कपालं करैः खट्वाङ्गं ददतं त्रिनेत्रविलसत् पञ्चाननं सुन्दरं व्याघ्रत्वक्परिधानमब्जनिलयं श्रीनीलकण्ठं भजे श्रीनीलकण्ठं भजे श्रीनीलकण्ठं भजे। अथ स्तोत्रम्। ॐ नमो नीलकण्ठाय श्वेतशरीराय सर्पालङ्कारभूषिताय भुजङ्गपरिकराय नागयज्ञोपवीताय अनेकमृत्युविनाशाय नमः। युगयुगान्तकालप्रलयप्रचण्डाय प्रज्वालमुखाय नमः। दंष्ट्राकरालघोररूपाय हों हों फट् फट् स्वाहा। ज्वालामुखाय मन्त्रकरालाय प्रचण्डार्कसहस्रांशु प्रचण्डाय नमः। कर्पूरमोदपरिमलाङ्गाय नमः। ईं ईं नील महानील वज्रवैलक्ष्य मणिमाणिक्य मुकुटभूषणाय हन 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 दहन दहनाय श्री अघोरास्त्रमूलमन्त्र ॐ ह्रां ॐ ह्रीं ॐ ह्रों स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह कह मद मद दहन दहनाय श्री अघोरास्त्रमूलमन्त्र जरा मरण भय होम होम फट फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य मानव बंधनाय अपस्मार भूत वैताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय होम होम फट फट स्वाहा। आत्ममंत्र संरक्षणाय नमः। ॐ ह्रां ह्रीं ह्रां नमो भूतडामरी ज्वालवश भूतानां द्वादश भूतानां त्रयोदश षोडश प्रेतानां पंचदश डाकिनी शाकिनीनां हन हन दहन दारनाथ एकाहिक द्वयाहिक त्रयाहिक चातुर्थिक पंचाहिक व्याघ्रपादान्तवातादि वातसरिक कफ पित्तक काश श्वास श्लेष्मादिकं दह दह छिन्दि छिन्दि श्री महादेव निर्मित स्तंभन मोहन वश्याकर्षणोच्चाटन कीलनोद्वेषण इति षट् कर्मणि वृत्य हूं हूं फट् फट् स्वाहा। वातज्वर मरण भय छिन्न छिन्न नेह नेह भूतज्वर प्रेतज्वर पिशाचज्वर रात्रिज्वर शीतज्वर तापज्वर बालज्वर कुमारज्वर। अमित ज्वर दहन ज्वर ब्रह्म ज्वर विष्णु ज्वर रुद्र ज्वर मारी ज्वर प्रवेश ज्वर कामादि विषम ज्वर प्रचंड घराय प्रथमेश्वर शीघ्रं हुं हुं फट् फट् स्वाहा। ॐ नमो नीलकंठाय दक्ष ज्वर ध्वंसनाय श्री नीलकंठाय नमः। श्री नीलकंठाय नमः। श्री नीलकंठाय नमः। फलश्रुतिः सप्तवारं पठेत् स्तोत्रं मनसा चिन्तितं जपेत् तत्सर्वं सफलं प्राप्तं शिवलोकं स गच्छति। इति श्री नीलकंठ अघोरास्त्र स्तोत्रं सम्पूर्णम्।